ஸ்ரீ குருபியோ நமக. அனைவருக்கும் நமஸ்காரம். இன்று மகா சிவராத்திரி. எல்லோரும் அவசியம் இந்த பில்வ அஷ்டோத்திர சதநாம ஸ்தோத்திரம் பாராயணம் செய்ய வேண்டும். சிவபெருமானுக்கு விருப்பமுடையது வில்வம். இந்த மகா சிவராத்திரி தினத்தில் வில்வம் மற்றும் அநேக புஷ்பங்கள் வைத்து சிவ பூஜை அர்ச்சனை செய்வதும் சிவ தியானம் செய்வதும் மிக மிக விசேஷமானது. உன்னதமான பலன்களை தரவல்லது. நமது தரித்திரத்தை போக்கி செல்வத்தை அள்ளி தரவல்லது. அபமிருத்யுவையும் யம பயத்தை போக்கவல்லது. நமது பிறவி பிணியை நீக்கி சுக சௌக்கியங்களை தந்து பின் நமக்கு நற்கதிக்கும் வழிவகுக்கும். இன்று சிவபெருமானுக்கு ஒரே ஒரு வில்வ தலத்தை சமர்ப்பிப்பதால் இந்த வில்வ அஷ்டோத்திரத்தை சொல்பவர்கள் கேட்பவர்கள் இதுவரை அறிந்தும் அறியாமலும் செய்த எந்த பாபமும் நொடியில் அழிந்து போகுமாம். இன்று மகாதேவருக்கு பிரியமான வில்வம் ஒரே ஒரு வில்வம் சமர்ப்பித்தாலே அது கோட்டி கன்னியாதானம் செய்த பலனுக்கு சமம். ஆயிரக்கணக்கான கோடிக்கணக்கான பிராமணர்களுக்கு தானம் கொடுத்த பலன் கிடைக்குமாம். சொர்ணதானம், பூதானம், கோதானம் செய்த பலனும் கிடைக்கும். மேலும் காசி கஷேத்திரத்தில் வாசம் செய்த பலனும் கால பைரவரை தரிசித்த பலனும் கிடைக்கும். வில்வ மரத்தை பார்ப்பதும் தொடுவதும் அனைத்து கோரமான பாபங்களையும் அழிக்கக்கூடியது. இன்று உமாமகேஸ்வருக்கு ஒரே ஒரு வில்வ தளம் சமர்ப்பிப்பது ஒருவரை எப்பேற்பட்ட கடுமையான இன்னல்களிலிருந்தும் துன்பங்களிலிருந்தும் காக்குமாம். புத்திர பௌத்திர பேரையும் கொடுக்கக்கூடியது. கோடிக்கணக்கான யாகங்களின் பலனையும் பல புனித ஸ்தலங்களுக்கு யாத்திரை செய்த பலனையும் ஒரே ஒரு வில்வதளம் சமர்ப்பிப்பதால் கிடைக்கும். அப்புறம் ஏககாலே பட்டே நித்தியம் சர்வ சத்ரு நிவாரணம்னு இதோட பல ஸ்ருதியில சொல்லப்பட்டிருக்கு. இந்த வில்வ ஸ்தோத்திரத்தை ஒரே ஒரு முறை சொல்வதால் எதிரிகளின் தொல்லையெல்லாம் நீங்கும். இருமுறை சொல்வதால் விரும்பிய பலனை தரக்கூடியது. மூன்று முறை சொல்வதால் பெருமான் நீண்ட ஆயுள், ஆரோக்கியம், செல்வ செழிப்பை வாரி அளிக்கிறார். காரிய சித்தி உண்டாகிறது. அனைத்து காரியங்களிலும் வெற்றியும் புகழும் அடைவார் என்பதில் சந்தேகமில்லை அப்படின்னு இதோட பல ஸ்ருதி சொல்றது. இந்த மந்திரத்தை ஒரு நாளைக்கு ஒரு முறை, இருமுறை, மூன்று முறை சொல்பவர்கள் ஐஸ்வர்யத்தை பெறுவார்கள். சிவபெருமானின் இருப்பிடத்தில் வாழ்ந்து சிவபெருமானுடனேயே மகிழ்ந்து சிவ சாயுஜ்யம் அடைகிறார்கள் அப்படின்னு சொல்லப்பட்டது. கோட்டி ஜன்ம கிருதம் பாபம் அர்ச்சனேன வினஷ்யத்தினும் சொல்லப்படுது. இதை சொல்வதாலும் சொல்லி அந்த வில்வம் வைத்து அர்ச்சிப்பதாலும் கோடிக்கணக்கான பிறவிகளில் செய்த பாபங்கள் அழிக்கப்படுகின்றன. இந்த மந்திரத்தை கேட்பதாலேயே 7 பிறவிகளில் செய்த பாபங்கள் நீங்குமாம். மற்ற பிறவிகளிலும் செய்த பாபங்கள் இதை பாராயணம் செய்வதால் அழிக்கப்படுகின்றன. அன்றன்று செய்த பாபங்கள் இரவிலும் பகலிலும் அன்றன்று செய்த பாபங்கள் இதை தரிசிப்பதாலேயே அழியும். இதை மனதால் நினைப்பதாலேயே நொடிப்பொழுதிலும் செய்த பாபங்கள் அப்போது உடன் செய்த பாபங்களும் அழிந்து விடுமாம். இதன் உடன் வைத்திருப்பதாலேயே உடல் ஆரோக்கியமாக இருக்கும், பயம் முற்றிலும் அழியும் அப்படின்னு சொல்லப்பட்டிருக்கு இதோட பல ஸ்ருதியில. நாம ஸ்தோத்திரத்தை பார்க்கலாம். பில்வ அஷ்டோத்திர சதநாம ஸ்தோத்திரம். ஸ்ரீ கணேஷாய நமஹ. अथ बिल्व अष्टोत्तरशतनामस्तोत्रम्. त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पणं. त्रिशाखैः बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणं. सर्वत्रैलोक्यकर्तारं सर्वत्रैलोक्यपालनं सर्वत्रैलोक्यहर्तारं एकबिल्वं शिवार्पणं. नागाधिराजवलयं नागहारेण भूषितं नागकुण्डलसंयुक्तं एकबिल्वं शिवार्पणम्. अक्षमालाधरं रुद्रं पार्वती प्रियवल्लभं चन्द्रशेखरमीशानं एकबिल्वं शिवार्पणम्. त्रिलोचनं दशभुजं दुर्गादेहार्धधारिणं विभूत्यभ्यर्चितं देवं एकबिल्वं शिवार्पणम्. त्रिशूलधारिणं देवं नागाभरणसुन्दरं चन्द्रशेखरमीशानं एकबिल्वं शिवार्पणम्. गङ्गाधराम्बिकानाथं पणिकुण्डलमण्डितं कालकालं गिरीशं च एकबिल्वं शिवार्पणम्. शुद्धस्फटिकसङ्काशं शितिकण्ठं कृपानिधिं सर्वेश्वरं सदा शान्तं एकबिल्वं शिवार्पणम्. सच्चिदानन्दरूपं च परानन्दमयं शिवं। वागीश्वरं चिदाकाशम् एकबिल्वं शिवार्पणम्। शिपिविष्टं सहस्राक्षं कैलासाचलवासिनं हिरण्यबाहुं सेनान्यम् एकबिल्वं शिवार्पणम्। अरुणं वामनं तारं वास्तव्यं चैव वास्तवं ज्येष्ठं कनिष्ठं गौरीशम् एकबिल्वं शिवार्पणम्। हरिकेशं सनन्दीशम् उच्चैर्घोषं सनातनम् अघोररूपकं कुम्भम् एकबिल्वं शिवार्पणम्। पूर्वजावरजं याम्यं सूक्ष्मं तस्करनायकं नीलकण्ठं जगन्यं च एकबिल्वं शिवार्पणम्। सुराश्रयं विषहरं वर्मिणं च वरूदिनं महासेनं महावीरं एकबिल्वं शिवार्पणम्। कुमारं कुशलं कूप्यं वदान्यं च महारथं तौर्यातौर्यं च देव्यं च एकबिल्वं शिवार्पणम्। दशकर्णं ललाटाक्षं पञ्चवक्त्रं सदाशिवम् अशेषपापसंहारम् एकबिल्वं शिवार्पणम्। नीलकण्ठं जगद्वन्द्यं दीननाथं महेश्वरं महापापसंहारम् एकबिल्वं शिवार्पणम्। चूडामणीकृतविभुं वलयीकृतवासुकिं कैलासवासिनं भीमम् एकबिल्वं शिवार्पणम्। कर्पूरकुन्दधवलं नरकार्णवतारकं करुणामृतसिन्धुं च एकबिल्वं शिवार्पणम्। महादेवं महात्मानं भुजङ्गाधिपकङ्कणं महापापहरं देवम् एकबिल्वं शिवार्पणम्। भूतेशं कण्डपरशुं वामदेवं पिनाकिनं वामे शक्तिधरं श्रेष्ठम् एकबिल्वं शिवार्पणम्। फालेक्षणं विरूपाक्षं श्रीकण्ठं भक्तवत्सलं नीललोहितखट्वाङ्गम् एकबिल्वं शिवार्पणम्। कैलासवासिनं भीमं कठोरं त्रिपुरान्तकं वृषाङ्कं वृषभारूढम् एकबिल्वं शिवार्पणम्। सामप्रियं सर्वमयं भस्मोद्धूलितविग्रहं मृत्युञ्जयं लोकनाथम् एकबिल्वं शिवार्पणम्। दारिद्र्यदुःखहरणं रविचन्द्रानलेक्षणं मृगपाणिं चन्द्रमौलिम् एकबिल्वं शिवार्पणम्। सर्वलोकभयाकारं सर्वलोकैकसाक्षिणं निर्मलं निर्गुणाकारम् एकबिल्वं शिवार्पणम्। सर्वतत्त्वात्मकं साम्बं सर्वतत्त्वविदूरकं सर्वतत्त्वस्वरूपं च एकबिल्वं शिवार्पणम्। सर्वलोकगुरुं स्थाणुं सर्वलोकवरप्रदं सर्वलोकैकनेत्रं च एकबिल्वं शिवार्पणम्। मन्मथोदरणं शैवं भवभर्गं परात्मकं कमलाप्रियपूज्यं च एकबिल्वं शिवार्पणम्। तेजोमयं महाभीमम् उमेशं भस्मलेपनं भवरोगविनाशं च एकबिल्वं शिवार्पणम्। स्वर्गापवर्गफलदं रघुनाथवरप्रदं नगराजसुताकान्तम् एकबिल्वं शिवार्पणम्। मञ्जीरपादयुगलं शुभलक्षणलक्षितं फणिराजविराजं च एकबिल्वं शिवार्पणम्। निरामयं निराधारं निस्सङ्गं निष्प्रपञ्चकम् तेजोरूपं महारौद्रम् एकबिल्वं शिवार्पणम् सर्वलोकैकपितरं सर्वलोकैकमातरं सर्वलोकैकनाथं च एकबिल्वं शिवार्पणम् चित्राम्बरं निराभासं वृषभेश्वरवाहनं नीलग्रीवं चतुर्वक्त्रं एकबिल्वं शिवार्पणम् रत्नकञ्चुकरत्नेशं रत्नकुण्डलमण्डितं नवरत्नकिरीटं च एकबिल्वं शिवार्पणम् दिव्यरत्नाङ्गुलीस्वर्णं कण्ठाभरणभूषितं नानारत्नमणिमयम् एकबिल्वं शिवार्पणम् रत्नाङ्गुलीयविलसत् करशाकानकप्रभं भक्तमानसगेहं च एकबिल्वं शिवार्पणम् वामाङ्गभागविलसत् अम्बिकावीक्षणप्रियं पुण्डरीकनिभाक्षं च एकबिल्वं शिवार्पणम् सम्पूर्णकामदं सौख्यं भक्तेष्टफलकारणं सौभाग्यदं हितकरम् एकबिल्वं शिवार्पणम् नानाशास्त्रगुणोपेतं स्फुरन्मङ्गलविग्रहं विद्याविभेदरहितं एकबिल्वं शिवार्पणम् अप्रमेयगुणाधारं वेदकृद्रूपविग्रहं धर्माधर्मप्रवृत्तं च एकबिल्वं शिवार्पणम् गौरीविलाससदनं जीवजीवपितामहं कल्पान्तभैरवं शुभ्रम् एकबिल्वं शिवार्पणम् सुखदं सुखनाशं च दुःखदं दुःखनाशनं दुःखावतारं भद्रं च एकबिल्वं शिवार्पणम् सुखरूपं रूपनाशं सर्वधर्मफलप्रदम् अतीन्द्रियं महामायम् एकबिल्वं शिवार्पणम् सर्वपक्षिमृगाकारं सर्वपक्षिमृगाधिपं सर्वपक्षिमृगाधारम् एकबिल्वं शिवार्पणम् जीवाध्यक्षं जीववन्द्यं जीवजीवनरक्षकं जीवकृज्जीवहरणम् एकबिल्वं शिवार्पणम् विश्वात्मानं विश्ववन्द्यं वज्रात्मा वज्रहस्तकं वज्रेशं वज्रभूषं च एकबिल्वं शिवार्पणम् गणाधिपं गणाध्यक्षं प्रलयानलनाशकं जितेन्द्रियं वीरभद्रम् एकबिल्वं शिवार्पणम् त्र्यम्बकं मृडं शूरं अरिषड्वर्गनाशनं दिगम्बरं क्षोभनाशम् एकबिल्वं शिवार्पणम् कुन्देन्दुशङ्कधवलं भगनेत्रभिदुज्ज्वलं कालाग्निरुद्रं सर्वज्ञम् एकबिल्वं शिवार्पणम् कम्बुग्रीवं कम्बुकण्ठं धैर्यदं धैर्यवर्धकं शार्दूलचर्मवसनम् एकबिल्वं शिवार्पणम् जगदुत्पत्तिहेतुं च जगत्प्रलयकारणं पूर्णानन्दस्वरूपं च एकबिल्वं शिवार्पणम् सर्गकेशं महत्तेजं पुण्यश्रवणकीर्तनं ब्रह्माण्डनायकं तारम् एकबिल्वं शिवार्पणम् मन्दारमूलनिलयं मन्दारकुसुमप्रियं वृन्दारकप्रियतरम् एकबिल्वं शिवार्पणम् महेन्द्रियं महाबाहुं विश्वासपरिपूरकं सुलभासुलभं लभ्यम् एकबिल्वं शिवार्पणम् बीजाधारं बीजरूपं। निर्बीजं बीजवृद्धिदं परेशं बीजनाशं च एकबिल्वं शिवार्पणम्। युगाकारं युगाधीशं युगकृद्युगनाशनं परेशं बीजनाशं च एकबिल्वं शिवार्पणम्। दूर्जटिं पिङ्गळजटं जटामण्डलमण्डितं कर्पूरगौरं गौरीशं एकबिल्वं शिवार्पणम्। सुरावासं जनावासं योगीशं योगिपुङ्गवं योगदं योगिनां सिंहं एकबिल्वं शिवार्पणम्। उत्तमानुत्तमं तत्त्वम् अन्धकासुरसूदनं भक्तकल्पद्रुमस्तोमं एकबिल्वं शिवार्पणम्। विचित्रमाल्यवसनं दिव्यचन्दनचर्चितं विष्णुब्रह्मादिवन्द्यं च एकबिल्वं शिवार्पणम्। कुमारं पितरं देवं श्रितचन्द्रकलानिधिं ब्रह्मशत्रुं जगन्मित्रं एकबिल्वं शिवार्पणम्। लावण्यमधुराकारं करुणारसवारधिं भ्रुवोर्मध्ये सहस्रार्चिं एकबिल्वं शिवार्पणम्। जटाधरं पावकाक्षं वृक्षेशं भूमिनायकं कामदं सर्वदा गम्यं एकबिल्वं शिवार्पणम्। शिवं शान्तं उमानाथं महाध्यानपरायणं ज्ञानप्रदं कृत्तिवासं एकबिल्वं शिवार्पणम्। वासुक्युरगहारं च लोकानुग्रहकारणं ज्ञानप्रदं कृत्तिवासं एकबिल्वं शिवार्पणम्। शशाङ्कधारिणं भर्गं सर्वलोकैकशङ्करं शुद्धं च शाश्वतं नित्यं एकबिल्वं शिवार्पणम्। शरणागतदीनार्थ परित्राणपरायणं गम्भीरं च वषट्कारं एकबिल्वं शिवार्पणम्। भोक्तारं भोजनं भोज्यं जेतारं जितमानसं करणं कारणं जिष्णुं एकबिल्वं शिवार्पणम्। क्षेत्रज्ञं क्षेत्रपालं च परार्धैकप्रयोजनं व्योमकेशं भीमवेशं एकबिल्वं शिवार्पणम्। भवज्ञं तरुणोपेतं चोरिष्टं यमनाशनं हिरण्यगर्भं हेमाङ्गं एकबिल्वं शिवार्पणम्। दक्षं चामुण्डजनकं मोक्षदं मोक्षनायकं हिरण्यदं हेमरूपं एकबिल्वं शिवार्पणम्। महाश्मशाननिलयं प्रच्छन्नस्फटिकप्रभं वेदास्यं वेदरूपं च एकबिल्वं शिवार्पणम्। स्थिरं धर्मम् उमानाथं ब्रह्मण्यं चाश्रयं विभुं जगन्निवासं प्रथमं एकबिल्वं शिवार्पणम्। रुद्राक्षमालाभरणं रुद्राक्षप्रियवत्सलं रुद्राक्षभक्तसंस्तोमं एकबिल्वं शिवार्पणम्। फणीन्द्रविलसत्कण्ठं भुजङ्गाभरणप्रियं दक्षाध्वरविनाशं च एकबिल्वं शिवार्पणम्। नागेन्द्रविलसत्कर्णं महीन्द्रवलयावृतं मुनिवन्द्यं मुनिश्रेष्ठं एकबिल्वं शिवार्पणम्। मृगेन्द्रचर्मवसनं मुनीनां एकजीवनं सर्वदेवादिपूज्यं च एकबिल्वं शिवार्पणम्। निधनेशं धनाधीशं अपमृत्युविनाशनं लिङ्गमूर्तिमलिङ्गात्मं एकबिल्वं शिवार्पणम्। भक्तकल्याणदं व्यस्तं वेदवेदान्तसंस्तुतं कल्पकृत्कल्पनाशं च एकबिल्वं शिवार्पणम्। घोरपातकदावाग्निं जन्मकर्मविवर्जितं कपालमालाभरणम् एकबिल्वं शिवार्पणम्। मातङ्गचर्मवसनं विराड्रूपविदारकं विष्णुक्रान्तमनन्तं च एकबिल्वं शिवार्पणम्। यज्ञकर्मफलाध्यक्षं यज्ञविघ्नविनाशकं यज्ञेशं यज्ञभोक्तारम् एकबिल्वं शिवार्पणम्। कालाधीशं त्रिकालज्ञं दुष्टनिग्रहकारकं योगिमानसपूज्यं च एकबिल्वं शिवार्पणम्। महोन्नतमहाकायं महोदरमहाभुजं महावक्त्रं महावृद्धं एकबिल्वं शिवार्पणम्। सुनेत्रं सुललाटं च सर्वभीमपराक्रमं महेश्वरं शिवतरम् एकबिल्वं शिवार्पणम्। समस्तजगदाधारं समस्तगुणसागरं सत्यं सत्यगुणोपेतं एकबिल्वं शिवार्पणम्। माघकृष्णचतुर्दश्यां पूजार्थं च जगद्गुरोः दुर्लभं सर्वदेवानाम् एकबिल्वं शिवार्पणम्। तत्रापि दुर्लभं मन्येत् न भूमासेन्दुवासरे प्रदोषकाले पूजायाम् एकबिल्वं शिवार्पणम्। तटाकं धननिक्षेपं ब्रह्मस्थाप्यं शिवालयं कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। तुलसी बिल्वनिर्गुण्डी जम्बीरामलकं तथा पञ्चबिल्वमिति ख्यातम् एकबिल्वं शिवार्पणम्। अखण्डबिल्वपत्रैश्च पूजयेन्नन्दिकेश्वरम् मुच्यते सर्वपापेभ्यः एकबिल्वं शिवार्पणम्। सालङ्कृता शतवृत्ता कन्याकोटिसहस्रकं साम्राज्यपृथ्वीदानं च एकबिल्वं शिवार्पणम्। दन्त्यश्वकोटिदानानि अश्वमेधसहस्रकं सवत्सधेनुदानानि एकबिल्वं शिवार्पणम्। चतुर्वेदसहस्राणि भारतादिपुराणकं साम्राज्यपृथ्वीदानं च एकबिल्वं शिवार्पणम्। सर्वरत्नमयं मेरुं काञ्चनं दिव्यवस्त्रकं तुलाभागं शतावर्तम् एकबिल्वं शिवार्पणम्। अष्टोत्तरशतं बिल्वं योचयेल्लिङ्गमस्तके अधर्वोक्तम् अदेभ्यस्तु एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासं च कालभैरवदर्शनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। अष्टोत्तरशतश्लोकैः स्तोत्राद्यैः पूजयेद्यथा त्रिसन्ध्यं मोक्षमाप्नोति एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्राणां भूहिरण्यसहस्रकं सर्वक्रतुमयं पुण्यम् एकबिल्वं शिवार्पणम्। पुत्रपौत्रादिकं भोगं भुक्त्वा चात्रयतेप्सितम् अन्ते च शिवसायुज्यम् एकबिल्वं शिवार्पणम्। विप्रकोटिसहस्राणां वित्तदाना च यत्फलम् तत्फलं प्राप्नुयात् सत्यम् एकबिल्वं शिवार्पणम्। त्वन्नाम कीर्तनं तत्त्वं तव पादाम्बुयः पिबेत् जीवन्मुक्तो भवेन्नित्यम् एकबिल्वं शिवार्पणम्। अनेकदानफलदम् अनन्तसुकृतादिकम् तीर्थयात्राखिलं पुण्यम् एकबिल्वं शिवार्पणम्। त्वं मां पालय सर्वत्र पदध्यानकृतं तव भवनं शाङ्करं नित्यम् एकबिल्वं शिवार्पणम्। उमया सहितं देवं सवाहनगणं शिवं भस्मानुलिप्त सर्वाङ्गम् एकबिल्वं शिवार्पणम्। सालग्रामसहस्राणि विप्राणां शतकोटिकम् यज्ञकोटिसहस्राणि एकबिल्वं शिवार्पणम्। अज्ञानेन कृतं पापं ज्ञानेनाभिकृतं च यत् तत्सर्वं नाशमायातु एकबिल्वं शिवार्पणम्। अमृतोद्भववृक्षस्य महादेवप्रियस्य च मुच्यन्ते कण्टकाघातात् कण्टकेभ्यो हि मानवाः। एकैकबिल्वपत्रेण कोटियज्ञफलं भवेत्। महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम्। एककाले पठेन्नित्यं सर्वशत्रुनिवारणम् द्विकाले च पठेन्नित्यं मनोरथफलप्रदम् त्रिकाले च पठेन्नित्यम् आयुर्वर्ध्योधनप्रदम् अचिरात् कार्यसिद्धिं च लभते नात्र संशयः। एककालं द्विकालं वा त्रिकालं यः पठे नरः लक्ष्मीप्रीप्तिः शिवावासः शिवेन सह मोदते। कोटिजन्म कृतं पापम् अर्चनेन विनश्यति। सप्तजन्म कृतं पापं श्रवणेन विनश्यति। जन्मान्तरकृतं पापं पठनेन विनश्यति। दिवारात्रकृतं पापं दर्शनेन विनश्यति। क्षणे क्षणे कृतं पापं स्मरणेन विनश्यति। पुस्तकं धारये देहि आरोग्यं भयनाशनं। पुस्तकं धारये देहि आरोग्यं भयनाशनम्। इति श्रीबिल्वाष्टोत्तरशतनामस्तोत्रं सम्पूर्णं। श्रीगुरुभ्यो नमः।